स्वस्ति न इन्द्रो वृद्धस्रावाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति नः इन्द्रः स्वस्ति नः एते वृद्धा श्रवाः स्वस्ति नः पूषा विश्ववेदाः इति विश्ववेदाः स्वस्ति नः तार्क्ष्यः अरिष्टनेमिरित्यारिष्टनेमिः स्वस्ति नः बृहस्पतिः दधातु स्वस्ति नो नः स्वस्ति स्वस्ति न इन्द्रो नः स्वस्ति स्वस्ति न इन्द्रः न इन्द्रो नो न इन्द्रो वृद्धस्रावा इन्द्रो नो न इन्द्रो वृद्धस्रावाः इन्द्रो वृद्धस्रावा इन्द्रो वृद्धस्रावाः स्वस्ति स्वस्ति वृद्धस्रावाः इन्द्रो वृद्धस्रावाः स्वस्ति वृद्धस्रावाः स्वस्ति स्वस्ति वृद्धस्रावा